ओम विष्णोत्पदे परमे मद्भुत्सः तद्विष्णुस्तवदे वीर्याय प्रगोण भीमकुशलो गिरिष्ठाः यस्योरिषत्रिषविक्रममेषु अधिक्षयन्ति भुवनानि विश्वा परो महत्रया दर्वावृदाना तदे महित्वमन्वश्नुवन्ति उभे दे विद्मरजसी पृथिव्या विष्णुदेवत्वं परमस्य वित्से विचक्रमे पृथिवीमेषयेतां क्षेत्राय विष्णुर्मनसेरसस्यन् ध्रुवासो वस्य गिरिरयोजनासः गुरुक्षिरिगुं सुजनिमाचकार निर्देव पृथिवीमेषयेतां विचक्रमे च दर्चसंमहित्वा रविष्णुरस्तु तपसस्तवीयान् पेशगृह्यस्य स्तविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि तदे पदं समूढमस्य वागुं सुरे त्रीणि पदानि चक्रमे विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यथ यतो व्रतानि पश्वसे इन्द्रस्य युध्यः सखा तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुरादधं तद्विप्रासोऽपि भन्यवोजागृवां सस्सन्धते विष्णोर्यत्परमं पदम् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ भूमिर्भूम्नाद्योर्वरिमान्तरिक्षं महित्वा उपस्थे देवयदि देग्निमन्नादवन्नाद्य यादवे आयङ्गौ कृष्णिरक्रमे दशनन्वादरं पुनः पितरं च प्रयन् शुभः त्रिगुंशद्धाम विराजति वाరి ముఖం మీద ఆదిశేషుడు ముఖం మీద ఏ రీతిలో ఒకసారి కనెక్ట్ वाक्पतंगाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्दश्चरतिरोचनः व्यख्यन्महिषस्सुवः यत्त्वा कृद्धः परो वपमन्युना यदवर्त्यः सुगर्भमग्ने तस्तव पुनस्तोद्धीवयामसि नित्ते मन्युवरोक्तस्य पृथिवीमनुधध्वसे आदित्या विश्वे तद्देवा वसवस्य समाभरन् मेदिनी देवी वसुन्धरा स्यात्मसुधा क्षेत्रं स्थानं ఒక దగ్గరనైనా శిరస్సు దగ్గరనైనా వేయాలి ప్రత్యస్య వహద్యుభిః అస్య ప్రాణాదపాశుద్ధభకులు చేయనమ్మా అది కాకొద్దు ఆయనకు ఇక్కడ కొంచెం దాకా ఇబ్బంది वाक्पतंगाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्दश्चरतिरोचनः व्यख्यन्महिषस्सुवः यत्त्वा कृद्धः परो वपमन्युना यदवर्त्य सुगर्भमग्ने दग्धः वनस्तोत्य ఏర్పాటు చేసుకోండి ఇప్పుడు నూనె అది ఇస్తాం अस्य प्राणादपानत्यन्दश्चरतिरोचनः व्यख्यन्महिषस्सुवः यत्त्वा कृद्धः परो वपमन्युना यदवर्त्य सुगर्भमग्ने दत्तः पुनस्तोद्धीवयामसि यक्ते मन्युपरोक्तस्य पृथिवीमनुदధ్వసే మిగతా వాళ్ళందరూ కొంచెం కూర్చోండి అమ్మ అమ్మ అక్కడికి వెళ్ళి ఆ మట్టి కలశాలు ఉన్నాయి అక్కడ కొన్ని నీళ్ళు పట్టుకొని రండి ఒకసారి శుద్ధి చేయడానికి 4 గిన్నెలు తీసుకురండి ప్రత్యస్య వహద్యుభిః